ఓం आपो वा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपन्ने समभवत् तस्यान्तर्मनसि कामः समवर्तताम् इदकं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनुक्तां कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीत् शतो बन्धुमथति निरविन्दन् हृदि प्रतीशा कवयो मनीषेति उपैनं तदुपनमति यत्कामो भवति य एवं वेद सतपोतप्यता सतपस्तप्त्वा शरीरमधूनुता तस्य यन्मागुं समासीतु ततोरुणाः केतवो वातरसना ऋषय उदतिष्ठन् ये नखाः ते वैखानसाः ये वालाः ते वालखिल्याः योरसः सोपाम् अन्तरतः कूर्मं भूतकं सर्पन्तं तमब्रवीत् मम वै तन्मागुं सा समभूत् नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीत् त्वं वै पूर्वकं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधात्।